नमस्कारः, सुप्रभातम्। अद्यतनी वार्ताः। भुवनेश्वरे स्थित कैपिटल चिकित्सालयः ओडिशा राज्यस्य चिकित्सालयेषु श्रेष्ठचिकित्सालयरूपेण सम्मानितः अभवत्। सम्प्रति भारतदेशः दूरवाणी उत्पादनक्षेत्रे अग्रसरः भवति। प्रतिघण्टायां 4 कोटितः अधिकमूल्यस्य दूरवाणी विदेशं प्रेषयति। एल्विस् यादवः सर्पविष अपराधघटना आरक्षिणां समक्षं स्वीकृतवान्। पश्चिमबङ्गराज्ये निर्माणाधीनः 5-तलविशिष्टं गृहं भग्नम् अभवत्। 2 मृतः, 20 गुरुतराः सन्ति। बालेश्वर जिल्लायाः भोगराई निकषा वज्राघाते एकस्य जनस्य मृत्युः अभवत्। उत्तरप्रदेशस्य समाजवादीदलस्य नेतारम् आजम खानं MP MLA न्यायालयेन 7 वर्षपर्यन्तं कारावासः एवं 5 लक्षरूप्यकाणि दण्डरूपेण प्रदत्तः। अमेरिकादेशस्य नेता डोनाल्ड ट्रम्प उक्तवान् यदि अहं राष्ट्रपतिः न भविष्यामि तर्हि समग्रदेशे रक्तनदी प्रवाहितः भविष्यति। ह्यः आरभ्य प्रतिसप्ताहे षड्दिनं भुवनेश्वरतः विशाखापट्टणपर्यन्तं वन्दे भारत रेलयानं प्रचलति। ओडिशा निमित्तं सतर्कसूचना। राजधानी भुवनेश्वरे भूतलजलस्तरः अधः गच्छति। आप नेतारः सत्येन्द्र जैनं शीघ्रम् आत्मसमर्पणं कर्तुं सर्वोच्चन्यायालयः अवदत्। सुवर्णः एवं रौप्यमूल्ये 4% यावत् ह्रासः अभवत्। ओडिशा प्रदेशे बिजू जनता दल एवं भारतीय जनता दलयोर्मध्ये सम्मेलनं भविष्यति। लिंगराजमन्दिरे विदेशी असदाचरण घटना। 18 दिवसमध्ये दोषी कारावासदण्डेन दण्डितः अभवत्। वोमेन्स् प्रीमियर लीग क्रिकेट क्रीडायाः प्रथमसंस्करणस्य अन्तिमक्रीडायां बेङ्गलूरुदलः विजयं कृतवान्। श्रीलंका बांग्लादेशयोर्मध्ये प्रचलितायां 3-दिवसीय क्रिकेट क्रीडायाम् अन्तिमदिवसे बांग्लादेशस्य 4 क्रीडाविद् गुरुतराः अभवन्। इति वार्ताः। धन्यवादः। जयतु भारतम्, जयतु संस्कृतम्।